श्रीगुरुभ्यो नमः। श्रीमद्धनुमद्भीममध्वान्तर्गतरामकृष्णवेदव्यासात्मकलक्ष्मीहयग्रीवाय नमः। अथ श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये खाण्डवदाहो नाम विंशोऽध्यायः। यज्ञोरुदाननरदेववन्द्यता प्रश्नर्षिपूजासु युधिष्ठिरोऽभूत्। धर्मानुशास्ति हरितत्त्वशंसनस्वराष्ट्ररक्षादिषु भीम आसीत्। स्त्रीधर्मसंशासनभृत्यकोशरक्षाव्ययादौ गुणदोषचिन्तने अन्तःपुरस्थस्य जनस्य कृष्णात्वासीद्धरेर्धर्मनिदर्शनी च बीभत्सुरासीत् परराष्ट्रमर्दने तेना नियम्यांस्तु जरासुतादीन् स कीचकादींश्च ममर्दभीमस्तस्यैव ते बलतो नित्यभीताः। राष्ट्रेषु भीमेन विमर्दितेषु जिताश्च युद्धेषु निरुद्यमास्ते बभूवुरासीद्धरिधर्मनिष्ठः प्रायेण लोकश्च तदीयशासनात्। आजीविनां वेतनदस्तदासीन्माद्रीसुतः प्रथमोऽथ द्वितीयः सन्धानभेदादिषु धर्मराजपश्चाच्च खड्गी स बभूव रक्षन्। धृष्टद्युम्नस्तत्र सेनाप्रणेता शक्रप्रस्थे नित्यमास्तेतिहार्दात्। विशेषतो भीमसखा स आसीद्राष्ट्रं चैषां सर्वकामैः सुपूर्णम्। न वैष्णवो न दरिद्रो बभूव न धर्महानिश्च बभूव कस्यचित्। तेषां राष्ट्रे शासति भीमसेनेन व्याधितो नापि विपर्ययान्मृतिः। युधिष्ठिरं यान्ति हि दर्शनोत्सुकाः प्रतिग्रहायाप्यथया जनाय। कार्यार्थिनो नैव वृकोदरेण कार्याणि सिद्ध्यन्ति यतोऽखिलानि। गन्धर्वविद्याधरचारणाश्च सेवन्त एतां सततं समस्ताः। यथा सुरेन्द्रं मुनयश्च सर्व आयान्ति देवा अपि कृष्णमर्चितुम्। तेषां राष्ट्रे कार्तयुगा हि धर्माः प्रवर्तिता एव ततोऽधिकाश्च। वृद्धिश्च तस्मादधिका सुवर्णरत्नाम्बरादेरपि सस्यसम्पदाम्। अथोपयेमे शिशुपालपुत्रीं युधिष्ठिरो देवकीं नाम पूर्वाम्। स्वीयां भार्यां यत्सहजो धृष्टकेतुरनुह्लादः सवितुश्चांशयुक्तः। कृष्णासैवाप्यन्यरूपेण जाता काशीशपुत्रीयां प्रवदन्ति कालीम्। सा केवला भारती नान्यदेव्यस्तत्राविष्टास्तत्कृते काशीराजः। स्वयंवरार्थे नृपतीना जुहाव सर्वांस्तेऽपि ह्यत्र हर्षात् समेताः। तेषां मध्ये भीमसेनां स एषा मालामधात्तत्र जरासुताद्याः। क्रुद्धा विष्णोराश्रितानाक्षिपन्त आसेदुरुच्चैः शिवमास्तुवन्तः। वाक्यैर्वैदिकैस्तान् स भीमो जिज्ञे तर्कैः साधुभिः सम्प्रयुक्तैः। वेदाह्यदोषा इति पूर्वमेव संसाधयित्वैव सदागमैश्च। वेदाधिक्यं शैवशास्त्राणि चाहुर्वेदोज्झितानां बहुलाञ्च निन्दाम्। तथा शाक्तेयस्कान्दसौरादिकानां तत्रैवोक्तं छन्दसां वैष्णवत्वम्। विष्णोराधिक्यं तानि शास्त्राणि चाहुः शिवादिभ्यः कुत्रचिन्नैव वेदे। विष्णोत्कर्षः कथितो बौद्धपूर्वाश्चाहुर्विष्णुं परमं सर्वतोऽपि। लोकायताश्च क्वचिदाहुरग्र्यं विष्णुं गुरुं सर्ववरं बृहस्पतेः। सर्वागमेषु प्रथितोत एव विष्णुः समस्ताधिक एव मुक्तिदः। तेष्वागमेष्वेव परस्परं च विरुद्धता ह्यन्यपक्षेषु भूपाः। प्रत्यक्षतश्चात्र पश्यध्वमाशु बलं बाह्वोर्विष्णुपदाश्रयस्य। पूर्वं हि गङ्गा मम विष्णुपूजा विघ्नार्थमायाद्वामकरेण सा मे। नुन्ना परस्ताद्बहुयोजनं गता पुरे कुरूणां शिव आगतस्तदा। सव्याघ्ररूपी कपिलात्मिका मुमां परीक्षयन्मां हन्तुमिवाद्रवद्रुतं। समे युद्धे विजितो मूर्च्छितश्च गदाप्रहारादासलिङ्गान्तरस्थः। व्याघ्रेश्वरन्नामलिङ्गं पृथिव्यां ख्यातं तदास्ते तद्वदन्यत्र युद्धे।
तीरे गोमत्या हैमवते गिरौ हि जितस्तत्राप्यासशार्दूललिङ्गम् एवं प्रत्यक्षे विष्णुपदाश्रयस्य बलाधिक्ये किमु वक्तव्यमत्र विष्णोराधिक्ये क्षत्रियाणां प्रमाणं बलं विप्रे ज्ञानमेवेति चाहुः मया केदारे विप्ररूपी जितश्च रुद्रो विशल्लिङ्गमेवाशु भीतः ततः परं वेदविदामगम्यता शापं प्रादाच्छङ्करो व्रीडितोऽत्र एवं प्रत्यक्षे विष्णुबले प्रतीपं मनो यस्य ह्युत्तरं सब्रवीतु क्रोधाधिकश्चे क्षिप्रमायातु योद्धुमित्युक्तास्तेभ्याययुरात्तशस्त्राः विद्राव्यतान् बाणसङ्घैः समस्तान् जरासुतं गदया योधयित्वा बाहुभ्यां चैनं परिगृह्याशु विष्णोः पदोत्थायां प्राक्षिपद्देव नद्याम् सव्रीडितः प्रययौ मागधांश्च भूपैः समेतो भीमसेनो रथं स्वम् आरुह्य काशीश्वरपूजितश्च ययौ काल्याशक्रसनामकं पुरम् तस्यां त्रिलोकाधिकरूपसद्गुणैरासंवितायां रममाणः सुतञ्च शर्वत्रातन्नामा जनयत्पुरा यः समानवायुर्बलवीर्ययुक्तः कृष्णोऽपि गत्वा द्वारवतीं सरामः सत्यापितुर्वधकर्तारमेव शतधन्वानं हन्तुमैच्छत् स चैव ययाचे क्रूरं कृतवर्मानुयुक्तम् तावब्रूतां सर्वलोकैककर्तुर्नावां विरोधं मनसापि कुर्वः कृष्णस्य सर्वेशितुरित्यनूक्त आरुह्य चाश्वीं भयतः पराद्रवत् अन्वेवतं कृष्णरामौ रथेन यातौ 100 योजनानां दिनेन गत्वा मृतायां वडवायां पदैव सप्राद्रवत् कृष्णयेनं पदागात् छित्त्वा शिरस्तस्य चक्रेण कृष्णो जानन्न क्रूरे मणिमेतेन दत्तम् अप्यज्ञवल्लोकविडम्बनाय परीक्ष्यवासोऽत्र नेत्याह रामम् अविश्वासात् स तु सक्रोध एव ययौ विदेहानवसत्पञ्चचाब्दान् पार्थेभ्यो हार्यतां केशवस्य वशीकर्तुं धार्तराष्ट्रो बलङ्गात् बभूव शिष्योऽस्य तथा गदायामसन्निधानं केशवस्य प्रतीक्षन् तदा ययाचे भगिनीं च तस्य स च प्रतिज्ञामकरोत्प्रदाने ज्येष्ठं ह्येनं केशवो नातिवर्तेदित्येव मेने धार्तराष्ट्रः स तस्मात् जग्राहहस्तं दक्षिणं सत्यहेतोर्ददौ च रामः करमस्मै हलाङ्कम् रूपेण तस्या मोहितो धार्तराष्ट्रो विशेषतः कृष्णरामौ भगिन्याः स्नेहाद्वशं यास्यत इत्यगृह्णाद्धस्तं हलाङ्कं हलिनो रिपुघ्नम् जाता देवक्यां सा सुभद्रेति नाम्ना भद्रारूपेणानकदुन्दुभेस्तां कृत्वा पुत्रीं रोहिणी स्वामरक्षत् पूर्वं तु यासीत् त्रिजटैव नाम्ना सीतायाः प्रान्नित्यशुश्रूषणात् सा बभूव विष्णोर्भगिनी प्रिया च उमावेशाद्रूपगुणोपपन्ना पद्मेक्षणा चम्पकदामगौरी कृष्णो क्रूरं विवसन्तं भयेन सहार्दिक्यं चानयित्वा जगाद आनीय रामं च समस्तसात्वतां यदा वादीत् केशवः सन्निधाने मणिस्त्वय्यास्ते दर्शयेत्येव भीतस्तदा क्रूरो दर्शयद्रत्नमस्मै अव्याजतामात्मनो दर्शयित्वा हलायुधे केशवस्तस्य जानन् रत्नाकाङ्क्षामुग्रसेनस्य चैव मातुश्च साम्बस्य पुनर्बभाषे आस्तामक्रूरे मणिरन्यैरधार्यः सदा यज्ञाद्दानपतेः सधार्यः न सत्या कृष्णा वाञ्छितं किञ्चिदिच्छेत्तथापि तस्या योग्य इत्याह कृष्णः लब्ध्वा रत्नं दानपतिः सदैव सन्दीक्षितो भूद्यज्ञकर्मण्यतन्द्रः प्रदर्श्य कृष्णो हलिने रत्नमेतच्छक्रप्रस्थं पाण्डवस्नेहतोगात् वसन्नजस्तत्र बहूंश्च मासान् सफल्गुनो यान् मृगयां कदाचित् हत्वा मृगान् यमुनातीरसंस्थः सोऽन्यां कालिन्दीं ददृशे तत्स्वसारम् सा सूर्यपुत्री यमुनानुजाता तपश्चरन्ती कृष्णपत्नी त्वकामा
पृष्टार्जुनेनाह समस्तमेतत्पत्नीं च तां जगृहे वासुदेवः। ततो गत्वा नग्नजितो गृहं च स्वयंवरे सप्तवृषान् गृह्णात्। सर्वैरग्राह्यानसुरान्वरेण शिवस्य यैर्निर्जिता भूमिपालाः। ततो नीलान्तस्य सुताञ्चलेभे पूर्वन्नीला गोपकन्यापि यासीत्। सा देहे स्याः प्राविशत्पूर्वमेषा यस्मादेका द्विविधा सम्प्रजाता। पितृष्वसुर्मित्रविन्दा सुता च कृष्णे मालामासजद्राजमध्ये। विन्दानुविन्दौ भ्रातरावेव तस्यान्यषेधतान् धार्तराष्ट्रार्थमुग्रौ। पितृष्वसुस्तनयाञ्च द्वितीयां भद्रान् दत्तामाग्रहीद् भ्रातृभिः सह। विश्वेषान् देवानामवतारा हि पञ्चते कैकया भ्रातरोऽस्या हरेश्च। भक्ता नित्यं पाण्डवानां च तातोऽप्येषां वशे शैब्यनामर्भुरग्रे। स्वयंवरो लक्षणायास्तथासीद्यथा द्रौपद्या लक्ष्यवेधात्मकः सः। मद्रेषु तस्याश्च पिता पिनाकं स्वयंवरार्थं जगृहे गिरीशात्। लक्ष्यं च तत्सर्वतश्छन्नमेव द्वारं च तस्याप्युपरि स्म लक्षात्। छिन्नेषु नापातनीयं च तद्धि द्रौपद्यर्थात् तदशक्यं ततोऽलम्। तत्रा जग्मुर्मागधाद्याश्च सर्वे पार्था अपि द्रष्टुमिहाभ्युपाययुः। दुर्योधनाद्याश्च ससूतपुत्रा सज्जीकर्तुं धनुरप्युत्सहन्ते। केचिन्निपेतुर्धनुषैव ताडिता न वै केचिच्चालयितुं च शेकुः। दुर्योधनो मागधः सूतपुत्रः सज्जं कृत्वा लक्ष्यवीक्षान्न शेकुः। धनञ्जयः स्वात्मबलं प्रकाशयन् सज्जं कृत्वा धनुरैक्षच्च लक्ष्यम्। नैवाददे बाणमनिच्छयैव प्राप्याञ्जानन् केशवेनैव ताञ्च। भीमश्चापं लक्ष्यमप्येतदत्र द्रष्टुं च नैवैच्छदरीन्द्रधारिणः। योग्ये कर्मण्यायतंश्चापराधी स्यामित्यञ्जः पश्यमानो महात्मा। कृष्णस्ततश्चापमधिज्यमाशु कृत्वा चिन्त्यश्छिन्नबाणेन लक्ष्यम्। अपातयद्दुन्दुभयश्च दिव्यानेदुः प्रसूनं ववृषुः सुराश्च। कृष्णे ब्रह्माद्यैस्तूयमाने नरेन्द्रकन्यामालां केशवांसे निधाय। तस्थावुपास्याथ सर्वे नरेन्द्रा युद्धायागुः केशवं ह्यात्तशस्त्राः। विद्राव्यतान्मागधादीन् स कृष्णो भीमार्जुनाभ्यां सहितः पुरीं स्वाम्। ययावेता अष्टमहामहिष्यः कृष्णस्य दिव्यालोकसुन्दर्य इष्टाः। भैष्मी सत्या चैकतनुर्द्विधैव जाता भूमौ प्रकृतिर्मूलभूता। तयैवान्याः सर्वदानुप्रविष्टास्तासां मध्ये जाम्बवती प्रधाना। रामेण तुल्या जाम्बवती प्रियत्वे कृष्णस्यान्याः किञ्चिदूनाश्च तस्याः। यदा वेषो बहुलः स्याद्रमायास्तदा तासु प्रीयते केशवोऽलम्। यदा वेषो ह्रासमुपैति तत्र प्रद्युम्नतो विंशगुणाधिकाः स्युः। अनादितस्ताः केशवान्नान्यसंस्थारे मेताभिः केशवो द्वारवत्याम्। एवं कृष्णे द्वारकामध्यसंस्थे गिरिं भूपारैवतकं समाययुः। दुर्योधनाद्याः पाण्डवाश्चैव सर्वे नानादेश्या ये च भूपालसङ्घाः। आत्मानन्तान् द्रष्टुमभ्यागतान् स कृष्णो गिरौ रैवतके ददर्श। नमस्कृते सर्वनरेन्द्रमुख्यैः कृष्णे वैदर्भ्यासह दिव्यासनस्थे। एत्याकाशान्नारदः कृष्णमाह सर्वोत्तमस्त्वं त्वादृशो नास्ति कश्चित्। इत्याश्चार्यो धन्य इत्येव शब्दद्वये तूक्ते वासुदेवस्तमाह। दक्षिणाभिः साकमित्येव कृष्णं पप्रच्छुरे तत्किमिति स्म भूपाः। नारायणो मुनिमूचे वदेति शृणुध्वमित्याह स नारदोऽपि। कूर्मो दृष्टो विष्णुपद्यां मयोक्तस्त्वमुत्तमो नास्ति समस्तवेति। ऊचे गङ्गामुत्तमां सा जलेशमुमामूचे पृथिवीनामिकां सह। यामादृशा देवताः सर्वशस्ता धृतास्तया प्रथितत्वात् पृथिव्या।
शिवं शेषं गरुडं चाहसापि परावनात् पर्वतनामधेयान् तैरेवाहं मत्समाश्चैव देव्यो ध्रियन्त इत्येव त ऊचिरेऽथ ब्रह्माणमेवोत्तममाहसोऽपि वेदात्मिकां प्रकृतिं विष्णुपत्नीम् सैका देवी बहुरूपा बभाषे युक्ता यदाहङ्ज्ञेन नारायणेन यज्ञक्रियामानिनी यज्ञनाम्नी तदोत्तमा तत्प्रवेशात्तदाख्या विष्णुमाविष्टा यज्ञनाम्नी तदङ्कस्थिता शोचे केशवो ह्युत्तमोऽलम् न तत्समश्चाधिकोतः कुतः स्यादृशे सत्यन्नान्यथेति स्म भूयः तयोक्तोऽहन्नावतारेषु कश्चिद्विशेष इत्येव यदुप्रवीरम् सर्वोत्तमोऽसीत्यवदं स चाह न केवलं मेङ्कगायाश्रियोऽहम् सदोत्तमः किन्तु यदा तु सा मे वामार्धरूपा दक्षिणानामधेया यस्मात् तस्या दक्षिणतस्थितोऽहं तस्मान्नाम्ना दक्षिणेत्येव सा स्यात् सा दक्षिणामानिनी देवता च सा च स्थिता बहुरूपा मदर्धा वामार्धो मे तत्प्रविष्टो यतो हि ततोऽहं स्यामर्धनारायणाख्यः तदाप्यस्या उत्तमोऽहं सुपूर्णो न मादृशः कश्चिदस्त्युत्तमो वा इत्येवावादीद्दक्षिणाभिः सहेति सर्वोत्तमत्वं दक्षिणानां स्मरन् सः ताभिश्चैताभिर्दक्षिणाभिः समेताद्वरिष्ठोऽहं जगतः सर्वदैव मत्सामर्थ्यान्नैव चानन्तभागो दक्षिणानां विद्यते नारदेति उक्तं कृष्णेनाप्रतिमेन भूपा अन्योत्तमत्वं दक्षिणानां च शश्वत् सेयं भैष्मी दक्षिणा केशवो यन्तस्याः श्रेष्ठः पश्यत राजसङ्घाः निरायुधांश्चक्र एकक्षणेन लोकश्रेष्ठान् दैवतैरप्यजेयान् व्रतं भीमस्यास्ति नैवाभिकृष्णमियामिति स्माज्ञया तस्य विष्णोः चक्रं रथस्याग्रहीत् स प्रणम्य कृष्णं सतं केशवोपाहरच्च एवं क्रीडन्तोऽप्यात्मशक्त्या प्रयत्नं कुर्वन्तस्ते विजिताः केशवेन ततः सर्वे नेमुरस्मै पृथा च सविस्मया वासुदेवन्ननाम एवं विधान्यद्भुतानीह कृष्णे दृष्टानि वः शतसाहस्रशश्च स्मादेशः ह्यद्भुतोऽप्युत्तमश्चेत्युक्ता नेमुस्तेऽखिला वासुदेवम् वाय्वाज्ञया वायुशिष्यः स सत्यमित्याद्युक्त्वा नारदो रुक्मिणीं च स्तुत्वा पुष्पं पारिजातस्य दत्त्वा ययौ लोकं क्षिप्रमब्जोद्भवस्य साक्षात् सत्या रुक्मिणीत्येकसंविद्विधा भूता नात्र भेदोऽस्ति कश्चित् तथापि सा प्रमदानां स्वभावप्रकाशनार्थं कुपिते वास सत्या रुक्मिण्या राजमध्ये प्रवेशात्स्तवादृशेः पुष्पदानाच्च देवीं कोपाननं दर्शयन्तीमुवाच विडम्बनार्थं कामिजनस्य कृष्णः दातास्म्यहं पारिजातं तरुन्त इत्येव तत्राथागमद्वासवोऽपि सर्वैर्देवैर्भौमजितोऽप्यदित्यास्तेनैवाथो कुण्डलाभ्यां मृताभ्यां तदैवा गुरुमुनयस्तेन नुन्ना बदर्यास्ते सर्व एवाशु कृष्णम् ययाचिरे भौमवधाय नत्वा स्तुत्वा स्तोत्रैर्वैदिकैस्तान्त्रिकैश्च इन्द्रेण देवैः सहितेन याचितो विप्रैश्च सस्मारविहङ्गराजम् आगम्य नत्वा पुरतस्थितं तमारुह्य सत्यासहितो ययौ हरिः त्यैव या प्रकृतिस्वेच्छयैव जगच्छिक्षार्थं द्वादशीं भीमसंज्ञाम् उपोष्य बभ्रे कोटिधाराजलस्य विष्णोः प्रीत्यर्थं सैव हि सत्यभामा तया युक्तो गरुडस्कन्धसंस्थो दूरानुयातो वज्रभृताप्यनुज्ञाम् दत्त्वा मुष्मै प्रययौ वायुजुष्टामाशां कृष्णो भौमवधे धृतात्मा भौमो ह्यासीद् ब्रह्मवरादवध्यो न शस्त्रभृज्जीयस इत्यमुष्मै दत्तो वरो ब्रह्मणा तद्वदेव तस्यामात्यानां तद्वदवध्यता च भौमेन जेयत्वमपि ह्यमीशां दत्तं भौमाय ब्रह्मणा क्रोडरूपात्
विष्णोर्जाता यास्य दुर्गं च दत्तं प्राग्ज्योतिषन्नाम पुरं समस्तैः आसीद्बाह्ये गिरिदुर्गं तदन्तः पानीयदुर्गं मौरवं पाशदुर्गम् तस्याप्यन्तः क्षुरधारोपमन्तत्पाशाश्च ते 6,000 सुघोराः अभेद्यत्वमरिभिरतार्यता च दत्ता दुर्गाणां ब्रह्मणाराधितेन तस्यामात्याः पीठमुरौ निशुम्भः यग्रीवौ 5 जनश्च शूराः सङ्कल्प्यतान् लोकपालानहं च ब्रह्मेत्यद्धा भाषमाणः सास्ते हन्तुं कृष्णो नरकं तत्र गत्वा गिरिं दुर्गं गदया निर्बिभेद वायव्यास्त्रेणोदकं शोषयित्वा चकर्त खड्गेन मुरस्य पाशान् थाभिपेतुर्मुरपीठौ निशुम्भः यग्रीवौ 5 जनश्च शूराः ताञ्छैलशस्त्रास्त्रशिलाभिवर्षिणश्चक्रे व्यसूंश्चक्रनिकृत्तकन्धरान् तेषां सुताः 7 सप्तोरुवीर्यावरादवध्या गिरिशस्याभिपेतुः तानस्त्रशस्त्राभिमुचः शरोत्तमैः समर्पयामास समृत्य वेच्युतः हत्वा 35 मन्त्रिपुत्रान् जगाम भौमस्य सकाशमाशु श्रुत्वा भौमः कृष्णमायातमारादक्षौहिणी 30 जघ्ने सेनाङ्गरुडः पक्षपातैः पादं शेषं केशवः सायकौघैः थाससादाशु भौमोच्युतं मुञ्चन् बाणानस्त्रसम्मन्त्रितान्द्राक् विव्याधतं केशवः सायकौघैर्भौमः शतघ्नीं ब्रह्मदत्ताममुञ्चत् अच्छेद्यो भेद्यो नित्यसंवित्सुखात्मा नित्याव्ययः पूर्णशक्तिः स कृष्णः निगीर्यतान् देववरः शतघ्नीन् नित्याश्रान्तो दर्शयच्छ्रान्तवच्च बहून् वरान् ब्रह्मणोऽन्येष्वमोघान् मोघीकृतान् वीक्ष्य परात्परेशः भवेत् कथञ्चित् बहुमानेन युक्त इत्येव कृष्णो दर्शयच्छ्रान्तवत्स्वम् तदा दृप्तन्नरकं वीक्ष्य देवी सत्या ददे कार्मुकं शार्ङ्गसंज्ञम् चकारतं यतमानं च भौमन्निरायुधं विरथं च क्षणेन आलिङ्घ्य कृष्णः सत्यभामां पुनश्च रथान्तरे संस्थितं भौममुग्रम् सृजन्तमस्त्राण्यरिणा निकृत्तस्कन्धं मृत्योरर्पयामास शीघ्रम् समन्त्रिभिर्मन्त्रिपुत्रैः समेतो जगाम कृष्णावज्ञयान्धन्तमश्च तदाविष्टो वायुरगाच्च कृष्णमन्तःपुरं प्राविशत् सत्य एषः तदा भूमिः 5 भूतावराया यस्याञ्जज्ञे नरकः श्रीवराहात् मूलप्रकृत्यैव भूम्या नितान्तमाविष्टाया सागमत्कृष्णपादौ सादित्यास्ते कुण्डले पादयोश्च निधाय पौत्रं भगदत्तसंज्ञम् समर्पयामास तस्याभिषेकं प्राग्ज्योतिषे कारयामास कृष्णः संस्थाप्यतं सर्वकिरातराज्ये भौमाहृतं वैश्रवणाद्बलेन शिवेन दत्तं धनदायाति सत्वं भगदत्ते धात्सु प्रतीकं रमेशः करीन्द्रमेकं तन्निधायैव तस्मिन् कृत्वा प्रसादं च वसुन्धरायाः चतुर्दन्तान् 6,000 करीन्द्रान् पयोब्धिजान् प्राहिणोद्वारवत्यै नराधिपान् देवगन्धर्वनागान् जित्वा नीतं हेमरत्नोच्चराशिं 102 योजनानां समृद्धं समन्ततः प्राहिणोत्स्वां पुरीं सः महावीर्यैर्नैरृतैराक्षसेन्द्रैर्भौमानीतैर्निरतिं योधयित्वा सप्राहिणोत्सर्वरत्नोच्चराशिङ्गजांश्च नारायण आदिदेवः तत्रापश्यत् कन्यका भूमिपानां भौमानीताः समरे तान् विजित्य द्व्यष्टौ सहस्राणि शतं च रूपशीलोदारा अक्षताः सद्व्रतस्थाः काश्चित्तत्रासन् देवगन्धर्वकन्यास्तासां प्रधाना त्वष्ट्रुपुत्रीकशेरुः पुत्रा अग्नेः पूर्वमासंश्च तेऽथस्त्री त्वप्राप्त्यै चक्रुरुग्रन्तपश्च भार्या त्वार्थे वासुदेवस्य योषित्तनुं तासामिच्छतीनां समीरः
अदाद्वरं तपसाराधितः सन् स्त्रीभूतास्ते बदरीं सम्प्रजग्मुः नारायणं तत्र शुश्रूषमाणाः प्राप्याप्सरस्त्वं राजकुलेषु जाताः काश्चित् स्वर्गे तानिशम्यैव कृष्णं वव्रुः पतिं सर्वगुणाभिरामम् आजानदेवैः सर्वगुणैः समास्ताः स्वभावतोऽथेन्दिरावेशतोतः गुणाधिकास्ताः शिबिकासु कृष्ण आरोपयित्वा प्राहिणोद्वारवत्यै समन्ततो योजनानां शते द्वे प्रवृद्धमिन्द्रस्य सरत्नपर्वतम् नित्यामृतस्राविजलेश्वरस्य छत्रं च दोर्भ्यां गरुडेऽन्यधाद्धरिः स्वयं च सत्यासहितः समारुहत्स चाश्रमेणैव ययौ त्रिविष्टपम् अभिप्रयातोऽखिललोकपालैर्जनार्दनः शक्रगृहं विवेश सम्पूजितः सत्यभामा सहायः शक्रेण शच्या सहितेन सादरम् ददावदित्या अपि कुण्डले शुभे समस्तदेवैर्मुनिभिश्च वन्दितः तमासुरावेशवशादजानति सत्याञ्च सर्वप्रभवौ जगत्प्रभू निर्दोषसौख्यैकतनूषु भाषिषस्ताभ्यां ददौ सादितिरात्मपुत्रवत् अथो सदानन्दचिदात्मदेहः स नन्दनोद्यानमजोऽनुरूपया अनन्तशक्तिः सह सत्यभामया विवेशरन्तुं प्रिययाखिलेश्वरः तयाच्युतोऽसौ कनकावदातया सुकुङ्कुमादिग्धपिशङ्गवाससा पूर्णेन्दुकोट्यौघजयन्मुखाब्जया रेमे मितात्मा जगदेकसुन्दरः सर्वर्तुनित्योदितसर्ववैभवे सुरत्नचामीकरवृक्षसद्वने सदैव पूर्णेन्दुविराजिते हरिश्चचारदेव्या पवनानुसेविते निर्दोषसंवित्तनुरत्र सत्तरुन्ददर्श सत्यामृतमन्थनोद्भवम् सा पारिजातं मणिकाञ्चनात्मकं समस्तकामप्रदमार्तिहारिणम् दृष्ट्वैव तं सुस्मितचन्द्रिकास्फुरन्मुखारविन्दासितलोललोचना कपोलनिर्भातचलत्सुकुण्डला जगाददेवाधिपतिं पतिं सती तरुर्जगज्जीवदमे गृहाङ्गणे संस्थापनीयो यमचिन्त्य पौरुष इतीरितस्तां कलशोपमस्तनीमालिङ्घ्य देवस्तरुमुद्बबर्ह स तेन वृक्षेण सहैव केशवस्तया च देव्यारुहदग्र्यपौरुषम् खगेश्वरं तच्च निशम्य शच्या प्रचोदितो वासव आगमत्सुरैः तानासुरावेशयुतान् हरेश्च बलप्रकाशाय समुद्यतान् सुरान् न्यवारयच्छार्ङ्गशरासनच्युतैर्हरिप्रिया बाणवरैः समस्तशः निरायुधं वैश्रवणं चकारचिक्षेप चाब्धौ गरुडो जलेश्वरम् प्रधानवायोस्तनयन्तु वायुं कोणाधिपं वह्नियमादिकानपि विबोध्य शार्ङ्गोत्थरवैश्वकान्तनूमावेशिता नामसुरैरगाद्धरिः ते बोधितास्तेन रणं विसृज्य ययुर्विदित्वा तमनादिपूरुषम् शिवं च शक्रार्थमुपागतं हरिर्व्यद्रावयच्छार्ङ्गविनिःसृतैः शरैः सवाहनो दूरतरे निपातितो गरुत्मता शम्भुरगाच्छराहतः विद्राविते बाणगणैश्च शौरिणा हरे हरौ वज्रमवासृजद्रुतम् शक्रो गृहीत्तं प्रहसञ्जनार्दनः करेण वामेन स चापजग्मिवान् अपाहसत्तं जगदेकसुन्दरी हरिप्रियाथो जगदेकमातरम् उवाच शक्रो जगताञ्जनित्रे प्रदर्शयामो वयमात्मशैशवम् जगाम चाथो शरणं जनार्दनं सुरैर्वृतो देवपतिः क्षमापयन् शृङ्गं च दत्त्वा मणिपर्वतस्य प्रणम्य देव्या सहितं जगद्गुरुम् यया च येनं परिरक्षणाय शचीपतिः केशवमर्जुनस्य जगादकृष्णोऽपि धरातलस्थितेन मय्यमुं कश्चन जेष्यतीति तमर्जुनार्थं वरमाप्यवासवः पुनः पुनश्चक्रधरं प्रणम्य प्रसन्नदृष्ट्या हरिणाभिवीक्षितो ययौ महाभागवतः स्वमालयम् कृष्णोऽप्यनुज्ञाप्य पुरन्दरं पुरीं निजां व्रजन्नभ्यधिकं व्यरोचत
किरीटधारी चलकुण्डलोल्लसन्मुखाम्बुजः पीतपटः सुकौस्तुभः विरोचमानस्य सदा जगत्प्रभोर्न वै विशेषः क्वचिदच्युतस्य तथापि तत्स्मारयितुं वचो भवेदपेक्षचाल्पज्ञमतिं पुराणगम् प्रविश्य चेशः स्वपुरीं स यादवैः सुपूजितोऽन्तः पुरमेत्य चाङ्गणे तरुं प्रियायान्यदधाद्गृहस्य सहैव शृङ्गेण च रत्नसद्गिरेः प्रदाय रत्नानि च सर्वसात्वतां यथेष्टतस्ता अपि कन्यकाः प्रभुः उद्वाह्य रेमे पृथगेव रत्नप्रसादसंस्थाभिरनन्तरूपः पृथक् पृथक् तासु दशैव पुत्रकान्यधत्तकन्यामपि सर्वशः प्रभुः प्रद्युम्नसाम्बावपि भानुचारुदेष्णौ च तेषान्नितराङ्गुणाधिकाः विवस्वतो यो वरजोदिते सुतः ख्यातश्च नाम्ना सवितेति कृष्णात् जातः स सत्या जठरेऽत्र नाम्ना भानुस्तु भैष्म्या अपि चारुदेष्णः स चारुदेष्णोऽपि हि विघ्नराजो येन्ये च कृष्णस्य सुताः समस्ताः ते चैव गीर्वाणगणास्तथान्ये ये द्वारकायान्निवसन्ति सर्वे तस्यां समस्तैरभिपूज्यमाने देवे स्वपुर्यान्निवसत्यनन्ते ययौ कदाचित् सतुरौक्मिणेयः साम्बेन सार्धं भुजगेन्द्रलोकम् अज्ञानतस्तैरभियोधितः स जिगाय सर्वानपि वासुकिञ्च विद्राप्य बाणैरथरत्नसञ्चयान् समाददे नेमुरमुन्ततस्ते तैः पूजितः साम्बसहाय आशुमयञ्च मायाविनमस्त्रवर्षैः विजित्यरुन्धानमनेन पूजितो ययौ रथेनाम्बरगेन नाकम् तत्रैव कृष्णेन तु पारिजाते हृते जयन्तं प्रजिगाय चाजौ संस्पर्धया यातममुष्य चानुजं साम्बोजयद्वृषभन्नाम शस्त्रैः अस्त्राणि तावस्त्रवरैर्निहत्य तयोश्च ताभ्यां प्रतिदग्धयानौ विद्राव्यतौ बाणवरैः सुरेन्द्रसम्पूजितौ यतुर्विद्ययाखे ययौ ततो नारद आगमद्रुतं ज्ञातुं हरेर्बहुभार्यासु वृत्तिम् सुविस्मितः प्रययौ तं प्रणम्य शक्रप्रस्थं पूजितश्चात्र पार्थैः साज्ञया ब्रह्मण आह कृष्णाङ्क्रमात् कर्तुं भीम एवैकसंस्थाम् अन्या देवी स्वापयित्वा शरीरे तस्या भारत्याः पूर्णभोगार्थमेव सुन्दोपसुन्दौ भ्रातरौ ब्रह्मवाक्यात् परस्परादन्यतो नैव वध्यौ तिलोत्तमार्थे निहतौ परस्परं तयोर्वधार्थे सृष्टया तेन दैत्यौ अतः पृथग्वत्सरतो भवत्सुक्रमात् कृष्णातिष्ठतां योऽन्ययुक्ताम् पश्येद्वोऽसौ वत्सरं तीर्थयात्रां कुर्यादिति स्माथ चक्रुस्तथा ते ततः कदाचिद्धर्मराजेन युक्तां शस्त्रागारे विप्रगोरक्षणार्थं शस्त्रादित्सुः फल्गुनोद्राक्षशस्त्रैर्दस्यून् हत्वा तीर्थयात्रोन्मुखोऽभूत् युधिष्ठिराद्यै सौहृदाद्वारितोऽपि ययौ सत्यार्थं स कदाचिद्युनद्याम् कुर्वन् स्नानं मायया नागबद्ध्वा हुतो लोकं भुजगानां क्षणेन तस्याः पिता गरुडेनात्तपत्युः पुत्राकाङ्क्षी चोदयामास पार्थं संवत्सरं ब्रह्मचर्ये तु पार्थैः कृष्णाहेतोः समये साधुबद्धम् पुनः पुनर्याच्यमानः स पार्थः पुत्रार्थमस्या भुजगेन तस्याम् उत्पादयामास सुतं कुजांशन्नाम्ने रावन्तं वरुणावेशयुक्तम् गुणाः पितुर्मातृजातिः सुतानां यस्मात् सतां प्रायशस्तेन नागः बली च पार्थ प्रथमोद्भवत्वान्मायाविदस्त्री च सुधार्मिकश्च ततो ययावर्जुनस्तीर्थयात्राक्रमेण पाण्ड्यान् तनयोऽस्य मात्रा सह त्यक्तो भुजगैर्देवलोके सम्पूजितोऽन्यवसद्दैवतैश्च सत्यात्ययान्नैव दोषोऽर्जुनस्य तेजीयसश्चिन्तनीयः कथञ्चित् श्रेष्ठापराधान्नान्यदोषस्य लेपस्तेजीयसान्निर्णयोऽयं हि शास्त्रे
अतिस्नेहाच्चाग्रजाभ्यां तदस्य क्षान्तं सुता पाण्ड्यराजेन दत्ता संवत्सरान्ते फल्गुनस्यानुरूपा चित्राङ्गदा वीरसेनेन तोषात् सवीरसेनस्त्वष्टुरंशो यमस्याप्यावेशयुक्सा च कन्या शचीः तारादेहे सूर्यजस्याङ्गसङ्गात् स्वर्गन्नागादन्तरिक्षादिहासीत् तेनैव हेतोर्नातिसामीप्यमासीत् तस्याः पार्थे पुत्रिका पुत्रधर्मात् तस्याञ्जातो बभ्रुवाहोऽर्जुनेन पूर्वं जयन्तः कामदेवांशयुक्तः पुत्रं वीरं जनयित्वार्जुनोतो गच्छन् प्रभासं शापतो ग्राहदेहाः अमूमुचच्चाप्सरसः स पञ्चताभिर्गृहीतः प्रविकृष्य तीरम् एवं हितासां शापमोक्षः प्रदत्तो यदाखिलावो युगपत् सम्प्रकर्षेत् एकस्तदा निजरूपाप्तिरेवेत्यलन्तुष्टेन ब्राह्मणेनानतानाम् प्राप्तः प्रभासं वासुदेवानुजातां शुश्रावरामेण सुयोधनोद्यताम् विचिन्त्य कार्यं यतिरूपं गृहीत्वा कुशस्थलीं प्रययौ तं समीपे प्राप्तं कृष्णः प्राहसत्संविजानन् सत्यासहायः शयनीयाधिरूढः सर्वज्ञा सा लीलया हासहेतुमपृच्छत्तं सोऽपि तस्यैव भाषे लीलाभाजौ दर्शनार्थं पुनस्तावगच्छतां रैवतं शैलराजम् आक्रीडोऽसौ वृष्णिभोजान्धकानां तत्रापश्यत् केशवः फल्गुनन्तम् स्वसुर्दाने सप्रतिज्ञां रहोऽस्मै चक्रे कृष्णोऽथा सदत्सर्ववृष्णीन् दृष्ट्वा गिरौ रौहिणेयो यतीन्द्रवेषं पार्थं ज्ञातियुक्तः प्रणम्य चक्रे पूजां फल्गुनोऽपि प्रणामं गुणज्येष्ठोऽसीति चक्रे बलाय सर्वज्ञं तं वाग्मिनं वीक्ष्य रामः कन्यागारे वर्षकाले निवासम् सत्कारपूर्वं कारयेत्याह कृष्णं नैवेत्यूचे केशवो दोषवादी युवा बली दर्शनीयोऽति वाग्मी नायं योग्यः कन्यकागारवासम् इत्युक्तवन्तं राम आहाप्तविद्येनास्मिन् शङ्केत्येव लोकाधिनाथम् नास्मन्मते रोचते त्वन्मतं तु सर्वेषान्नः पूज्यमेवास्तु तेन इत्युक्त्वा तं केशवः सोदरायै शुश्रूषस्वेत्याह सन्तं यतीन्द्रम् नित्या प्रमत्ता साधु सन्तोषयेति प्रोक्ता तथा सा करोत्सोऽपि तत्र क्रेमासान् वार्षिकान् सत्कथाभिर्वासं वाक्यं श्रद्दधानो हरेस्तत् सम्याचितः फल्गुनेनाह वाक्यं यद्वासुदेवस्तन्न जानाति कश्चित् ऋते पित्रोर्विपृथोः सात्यकेर्वासुभद्रान्ते प्रददानीति सत्यम् अस्त्रे शस्त्रे तत्त्वविद्यासु चैव शिष्यः शैनेयो वासुदेवेन्द्रसून्वोः तस्मादस्मै कथयामास कृष्णः स्वशिष्यत्वाद्विपृथोश्चापि सर्वम् अन्ये सर्वे वासुदेवस्य पार्थान् प्रियान् नित्यं जानमाना अपि स्म रामेणादिष्टा उद्धवोऽथाहुकाद्या हार्दिक्याद्या नैव दित्सन्ति जिष्णोः दुर्योधने दातुमिच्छन्ति सर्वे रामप्रियार्थं जानमाना हरेस्तत् अप्यप्रियं राक्षसावेशयुक्तास्तस्मात् सर्वान् वञ्चयामास कृष्णः प्रद्युम्नसाम्बप्रमुखाश्च वञ्चिताय युस्तीर्थार्थं रामयुक्ताः समग्राः पिण्डोद्धारन् तत्र महोत्सवेषु स्वावर्तयत्सु क्वचिदूचे सुभद्रा यते तीर्थान्याचरन् बान्धवांस्त्वमद्राक्षीर्नः क्वचिदिष्टान् स्म पार्थान् कुन्तीं कृष्णाञ्चेत्याह पृष्टः स पार्थवोमित्येतेषामाह चानामयं सः भूयः सावादीद् भगवन्निन्द्रसूनुर्गतस्तीर्थार्थं ब्राह्मणेभ्यः श्रुतो मे क्वचिद्दृष्टो भवतेत्योमिति स्म पार्थोऽप्यूचे क्वेति सा पृच्छदेनम् त्रैवेति स्मयमानं च पार्थं पुनः पुनः पर्यपृच्छच्छुभाङ्गी सोऽप्याहोन्मत्ते सोऽस्मिहीति स्मयंस्तां फुल्लाक्षीतं सा ददर्शातिहृष्टा ततो हर्षाल्लज्जया चोत्पलाक्षी किञ्चिन्नोचे पार्थयेनामुवाच कामाविष्टो मुख्यकालो ह्ययन्नावुद्वाहार्थे स्त्विति सा चैनमाह
नातिक्रमो वासुदेवस्य युक्तस्मात्तेन स्वपितृभ्यां च दत्ताम् युक्तो निजैर्बन्धुभिश्चोत्सवे मां समुद्वहेत्यथ कृष्णं सदध्यौ मातापितृभ्यां सहितोऽथ कृस्तत्रैवायाद्वासवश्चाथ शच्या समं मुनीन्द्रैः फल्गुनेन स्मृतः सन् तत्रैवागात्प्रीतियुक्तो निशायाम् कृष्णस्ततः पुरुहूतेन साकं तयोर्विवाहं कारयामास सम्यक् मातापितृभ्यां सात्यकिनापि युक्तो महोत्सवेऽन्याविदिते मुनीन्द्रैः ततः कृष्णस्यन्दनं फल्गुनार्थे निधाय स्वं प्रययौ तद्रजन्याम् गते च शक्रे रथमारुरोह प्रातः पार्थः सहितो भार्ययैव सर्वायुधैर्युक्तरथं समास्थिते गृहीतचापे फल्गुने द्वारवत्याम् आसीद्रावः किङ्किमेतत्त्रिदण्डी कन्यां हरत्येष कोदण्डपाणिः ततस्तु तं सतनुत्रं महेन्द्रदत्ते दिव्ये कुण्डले वाससी च दिव्यानि रत्नानि च भूषणानि दृष्ट्वा बिभ्राणं रक्षिणो वारयन् स्म ततः स आबद्धतलाङ्गुलित्रः सतूणीरश्चापमायम्य बाणैः चक्रेऽन्तरिक्षं प्रदिशो दिशश्च निरन्तरं शिक्षया विद्यया च चक्रे सारथ्यं केशवेनैतदर्थं सुशिक्षिता तस्य सम्यक् सुभद्रा तया पार्थो वारितो नैव कञ्चिद्भिन्नत्वचं कृतवान् क्रीडमानः सुशिक्षया त्वद्भुतया शरौघैर्विद्राव्यतान् भीषयित्वैव सर्वान् निर्गत्य पुर्या विपृथुं ददर्श रामेण पुर्या रक्षणे सन्नियुक्तम् प्रियं कुर्वन्निव रामस्य सोऽपि व्याजेन पार्थं सेनयैवावृणोत्तम् कृष्णादेशान्नैव पार्थस्य चक्रे सम्यग्रोधं युयुधे चच्छलेन एको ह्यसौ मरुतां सौम्यनामा शुश्रूषार्थं वासुदेवस्य जातः तं यादवं शरवर्षैर्ववर्ष यथा क्षतन्न भवेत् सव्यसाची निरायुधं विरथं चैव चक्रे पार्थस्येनान्तस्य नैवाहनच्च दृष्ट्वा शरांस्तस्य तीक्ष्णांस्त्वचोऽपि नच्छेदकान् विपृथुस्तन्तुतोष शिक्षां पार्थस्याधिकां मानयान उपेत्य पार्थं च शशंस सर्वाम् आज्ञां विष्णोः सन्नियुध्यन्निवास्मै कृत्तायुधः फल्गुनेनैव पूर्वम् ततः पराजितवच्छीघ्रमेत्य शशंस सर्वं हलिनेऽथ सोऽपि प्रद्युम्नसाम्बादियुतोऽथ कोपादायात्पुरीं हन्तु कामोऽर्जुनं च कृष्णोऽपि सर्वं विपृथोर्निशम्य प्राप्तः सुधर्मां विमना इवासीत् अवाङ्मुखस्तत्र यदुप्रवीराः प्रद्युम्नाद्या आहुरुच्चैर्नदन्तः मायाव्रतं विनिहत्य शीघ्रं वयं सुभद्रामानयामः क्षणेन इत्युक्तवाक्यानवदद्बलस्तान् कृष्णाज्ञया यान्तु न स्वेच्छयैव ज्ञातव्यमेतस्य मतं पुरस्ताद्धरेर्विरोधे न जयो भवेद्वः इत्युक्तवाक्ये हलिनि स्म सर्वे पप्रच्छुरानम्य जनार्दनन्तम् तथाब्रवीद्वासुदेवो मितौजाः शृण्वन्तु सर्वे वचनं मदीयम् पुरैवोक्तं तन्मया कन्यकाया मायाव्रतोऽसौ नार्हति सन्निधिस्थितिम् तां मे वाचन्नाग्रहीदग्रजोऽयं बहून् दोषान् व्याहरतोऽप्यतो मया अनुल्लङ्घ्यत्वादग्रजोऽनुप्रवृत्तः कन्यागृहे वासने कूटबुद्धेः अतीतश्चायं कार्ययोगो समक्षं हृता कन्यानोऽत्र कामानहानिः भूयस्तरां मानिनस्तस्य सा ज्ञाता च वो विपृथोः पार्थतास्य देया च कन्या नास्ति पार्थेन तुल्यो वरोऽस्माकं कौरवेयश्च पार्थः पौत्रश्च कृष्णस्य सुपूर्णशक्तेः पैतृष्वसेयो वीरतमो गुणाढ्यः अर्थ्योऽस्माभिः स्वयमेवाहरत्सशक्रात्मजो नात्र नः कार्यहानिः अनुद्रुत्यैनं यदि वः स्यात्पराजयो हानिर्दृढं यशसो वो भवेत् जित्वा यद्येनं कन्यका च हृता चेत्परामृष्टान्नैव कश्चिद्धिलिप्सेत्
अतो न मे रोचते वोऽनुयानमित्यूचिवानास तूष्णीं परेशः। श्रुत्वा हलीकृष्णवाक्यं बभाषे मायातचित्तं विदितं मयास्य। अस्यानुवृत्तिर्विजयाय न स्याच्छुभाय शान्त्यै परतश्च मुक्त्यै। ततोऽर्जुनो यत्र तिष्ठन्न कश्चित् पराभवं याति कृष्णाज्ञयैव। रथेन तेनैव ययौ स भार्यः शक्रप्रस्थं चाविशद्भ्रातृगुप्तम्। सम्भावितो भ्रातृभिश्चातुष्टैरूचेऽथ सर्वं तेषु यच्चात्मवृत्तम्। शान्तेषु वाक्यादात्मनो यादवेषु कृष्णो युक्तो हलिना गाच्च पार्थान्। सार्धं ययौ शकटैरत्नपूर्णैः शक्रप्रस्थं पूजितस्तत्र पार्थैः। ददौ तेषां तानि रामेण युक्तस्तथा कृष्णायै भूषणानि स्वसुश्च। मासानुषित्वा कतिचिद्रौहिणेयो ययौ पुरीं स्वां केशवोऽत्रावसच्च। बहून् वर्षान् पाण्डवैः पूज्यमानः प्रीतिं तेषामादधानोऽधिकां स्वाम्। आसन्नायाः पञ्चसुता गुणाढ्या विश्वे देवाः पञ्चगन्धर्वमुख्यैः। आविष्टास्ते चित्ररथाभिताम्रकिशोरगोपालबलैः क्रमेण। प्रतिविन्ध्यः श्रुतसोमः श्रुताख्यकीर्तिः शतानीकौतः श्रुतक्रियः। युधिष्ठिराद्यैः क्रमशः प्रजातास्तेषां द्वयोश्चावरजोऽभिमन्युः। चन्द्रांशयुक्तोऽतितराम्बुधोऽसौ जातः सुभद्रा जठरेऽर्जुनेन। धर्मेरशक्रांशयुतोऽफिनोश्च तथैव कृष्णस्य च सन्निधानयुक्। सर्वेऽपि ते वीर्यवन्तः सुरूपा भक्ता विष्णोः सर्वशास्त्रेष्वभिज्ञाः। मोदं ययुः पाण्डवास्तैः सुतैश्च विशेषतः सात्वतीनन्दनेन। ततः कदाचित् खाण्डवं कृष्णपार्थौ चिक्रीडिषु सत्यभामा सुभद्रे। आदाय यातौ परिचारकैश्च रथेन गन्धर्ववरानुगीतौ। स्वैरन्तयोस्तत्र विक्रीडतोश्च स्त्रीरत्नाभ्यां मन्दवातानुजुष्टे। वने प्रसूनस्तबकोरुराजिते जले च तिग्मद्युतिकन्यकायाः। भूत्वा विप्रस्तौ ययाचेन्नमेत्य कृशानुरूचेऽनुमते रमेशितुः। पार्थः कीदृक्तेन्नमिष्टं वदेति स चावादीद्वह्निरहं वनार्थी। प्रयाजान् देवाननुयाजांश्च शुल्कं हविर्दाने देवतानामयाचिषम्। बलह्रासस्तव भूयादिति स्म शप्त्वैव ते तांश्च ददुः पुरा मम। पुनः पूर्तिः केन मे स्याद्बलस्येत्यब्जोद्भवं पृष्टवानस्मि नत्वा। यदा वनं खाण्डवं हि त्वमत्सि तदा बलन्ते भवतीति सोऽब्रवीत्। शक्रस्येदं खाण्डवन्तेन विघ्नं करोत्यसौ तेन वां प्रार्थयामि। इत्युक्ते तं पार्थ ऊचे यदि स्याद्रथो धनुश्चाथ शक्रं निरोत्स्ये। नरावेशादन्नदानप्रतिश्रवात् स्वस्यापि शक्रस्य विरोधमैच्छत्। पार्थः कृष्णस्य प्रेरणाच्चैव वह्निः पार्थं ययाचे शक्रविरोधशान्त्यै। न हि स्वदत्तस्य पुनः स वैरं शक्रः कुर्यात् स्वयमिन्द्रो हि पार्थः। नाप्रेरितो विष्णुना तस्य रोधं पार्थः कुर्यादिति कृष्णं ययाचे। न चायुक्तः केशवेनैष शक्त इति स्म कृष्णादापभूयोऽप्यनुज्ञाम्। ययौ समीपं च हरेर्बदर्यामादाय चक्रं चामुतः केशवेदात्। चक्रं गोमन्ते कृष्णमायाद्धिपूर्वं भक्त्या वह्निः केशवेदात् पुनस्तत्। चक्रं च विष्णोर्बहुधा व्यवस्थितं तदग्निदत्तं प्राक्तनं चैकधासीत्। धनुश्च गाण्डीवमथाब्जजस्य करोति येनाखिलसंयतिं सः। अंशेन दत्तं तदुमापतेश्च शक्रस्य सोमस्य जलेशितुश्च। तेनैव ते जिग्युरथो जगत्त्रयं प्रसादतस्ते क्रमशोऽब्जयोनेः। अनन्यधार्यं विजयावहं च भारेण लक्षस्य समं शुभावहम्। रथं च शुभ्राश्वयुतं जयावहं तूणौ तथा चाक्षयसायकौ शुभौ। ध्वजं च रामस्य हनूमदङ्कमादाय सर्वं वरुणादर्जुनेदात्।
विशेषतो ध्वजसंस्थे हनूमत्यजेयता स्याज्जयरूपो यतोऽसौ सर्वं च तद्दिव्यमभेद्यमेव विद्युत्प्रभाज्या च गाण्डीवसंस्था गाण्डीवमप्यासकृष्णप्रसादाच्छक्यं धर्तुं पाण्डवस्याप्यधार्यम् देवैश्च तैर्ब्रह्मवराद्धृतं तद्ब्रह्मैव साक्षात् प्रभुरस्य धारणे इन्द्रस्य दत्तश्च वरस्वयंभुवा तेनापि पार्थस्य बभूव धार्यम् इन्द्रो ह्यसौ फल्गुनत्वेन जातस्ततः सोऽस्त्रैः शरशालाञ्चकार आयोजनद्वादशकाभिविस्तृतं पुरञ्चकाराशु पुरन्दरात्मजः हुताशनोऽप्याशुवनं प्रगृह्य प्रभक्षयामास समुद्धतार्चिः प्रभक्ष्यमाणं निजकक्षमीक्ष्य सन्धुक्षयामास तदाशुषुक्षणिम् अक्षोपमाभिर्बहुलेक्षणोऽम्भसान् धाराभिराक्षुब्धमनाः क्षयाय अस्त्रैस्तु वृष्टिं विनिवार्य कृष्णः पार्थश्च शक्रं सुरपूगयुक्तम् अयुध्यतां सोऽपि पराजितो भूत्प्रीतश्च दृष्ट्वा बलमात्मनस्तत् स्नेहं च कृष्णस्य तदर्जुने धृतं विलोक्य पार्थस्य बलं च तादृशम् निवर्त्य मेघानतितुष्टचित्तः प्रणम्य कृष्णं तनयं समाश्लिषत् विष्णुश्च शक्रेण सहेत्य केशवं समाश्लिषन् निर्विशेषोऽप्यनन्तः स केवलं क्रीडमानः स शक्रस्थितो हि पूर्वं युयुधे न किञ्चित् ब्रह्मा च शर्वश्च समेत्य कृष्णं प्रणम्य पार्थस्य च कृष्णनाम सञ्चक्रतुश्चापि शिक्षाप्रकर्षाच्चक्रुश्च सर्वे स्वास्त्रदाने प्रतिज्ञाम् ज्ञातास्ते प्रययुः केशवेन क्रीडार्थमिन्द्रो युयुधे हि तत्र प्रीत्या कीर्तिं दातुमप्यर्जुनस्य ततस्तुष्टः सह देवैर्ययौ स्वः दैत्याश्च नागाश्च पिशाचयक्षा हताः सर्वे तद्वनस्था हिताभ्याम् ऋते चतुष्पक्षिणश्चाश्वसेनं मयं च नान्यत् किञ्चिदासात्रमुक्तम् अयमग्ने जरितेत्यादिमन्त्रैस्तुत्वा वह्निं पक्षिणो नैव दग्धाः स चाश्वसेनः पुत्रकस्तक्षकस्य मात्राग्रस्तः प्रातिलोम्येन कण्ठे छिन्नेऽर्जुनेनान्तरिक्षे पतन्त्यास्तस्याः शक्रेणावितश्छिन्नपुच्छः वधान्मातुः पुच्छभङ्गाच्च रोषाद्धन्तुं पार्थं कर्णतूणीरगोऽभूत् मयः कृष्णेनात्तचक्रेण दृष्टो ययौ पार्थं शरणं जीवितार्थी पार्थार्थमेनन्न जघान कृष्णः स्वभक्तश्चेत्यतिमायं रमेशः देवारिरित्येव मयि प्रकोपः कृष्णस्य तेनाहमिमं पुरन्दरम् पार्थात्मकं शरणं यामि तेन कृष्णप्रियस्यामिति तस्य बुद्धिः प्राणोपकृत्प्रत्युपकारमाशु किन्ते करोमीति स पार्थमाह कृष्णप्रसादाद्धि भवान् विमुक्तस्तस्मै करोत्वित्यवदत् स पार्थः कृष्णोऽपि राज्ञोऽतिविचित्ररूपसभाकृतावादिशत्तां सचक्रे अनिर्गमं प्राणिनामर्थितौ तौ हुताशनेनाथ विधाय जग्मतुः दृष्ट्वा च तौ पाण्डवाः सर्व एव महामुदं प्रापुरे तन्निशम्य कृष्णोऽपि पार्थैर्मुमुदेनन्तशक्तिः सुखज्ञानप्रभवौदार्यवीर्यः इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये खाण्डवदाहो नाम विंशोऽध्यायः। श्रीमध्वेषार्पणमस्तु।